अधुना अस्माकं छात्राः अत्र अष्टाध्यायीं पारायणं करोति। अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन दौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। अज्ञानान्धस्य लोकस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ अष्टाध्यायी सूत्रपाठः। अथ प्रथमोऽध्यायस्य प्रथमः पादः वृद्धिरादये चले गुणः इको गुणवृद्धि न धातु लोप आर्धधातुके नीति च दीधिवे वीटां हलोऽनन्तरा संयोगः मुखनासिका वचनोऽनुनासिकः तुल्यस्य प्रयत्नं च भग्नं नाज्जलौ ईदूते द्विवचनं प्रगृह्यम् अथ सोमात् शे निपात एका जना उत् सम्बुद्धौ शाकल्यस्येतावनार्षे उन्यः उ ईदूतौ च सप्तम्यर्थे दादाप आद्यन्तवदेकस्मिन् तरप्तमपौघः बहुगणवतुडति संख्या श्नान्ताषड् दति च तक्तवतु निष्ठा सर्वादीनि सर्वनामानि विभाषादिसमासे बहुव्रीहौ न बहुव्रीहौ तृतीया समासे द्वन्द्वे च विभाषाजसि प्रथमजलमतयाल्पार्थकतिपयनेमाश्च पूर्वपरावरदक्षिणोत्तरापराधराणि व्यवस्थायामसंज्ञायां स्वमज्ञातिधनाख्यायाम् अन्तरं बहिर्योगोपसंज्ञानयोः वदादिनिपातमव्ययम् तद्धितश्च सर्वविभक्तिः कृण्वेजन्तः त्वातो सुङ्कसुनः अव्ययीभावश्च सर्वनामस्थानं सुडनपुंसकस्य न वेति विभाषा इज्ञनः सम्प्रसारणम् आद्यन्तौ टकितौ विदचोऽन्त्यात् परः एचैक्रस्वादेशे षष्ठीस्थाने योगा स्थानेन्तरतमः उरण्ड्रपरः अलोन्त्यस्य निच आदेः परस्य अनेकादिसर्गस्य स्थानिवदादेशो नल्विदौ अचः परस्मिन् पूर्वविधौ न पदान्तद्विर्वचनवरेयलोपस्वरसवर्णानुस्वार दीर्घजश्चर्विदिषु द्विर्वचनेचि अदर्शनं लोपः प्रत्ययस्य लक्ष्लुलुपः प्रत्ययलोपे प्रत्ययलक्षणं नलुमताङ्गस्य अचोन्त्यादिति अलोन्त्यात् पूर्व उपधा तस्मिन्निति निर्दिष्टे पूर्वस्य तस्मादित्युत्तरस्य स्वं रूपं शब्दस्य शब्दसंज्ञा अनुदित्सवर्णस्य च प्रत्ययः तपरस्तत्कालस्य आदिरन्तेन सहेता येन विदितदन्तस्य वृद्धिर्यस्य चामादिस्तद्वृद्धं त्यजादीनि च एं प्राचां देशे इति प्रथमोऽध्यायस्य प्रथमपादः।